श्रीगुरुभ्यो नमः। श्रीविठ्ठलकवचं। सूत उवाच शिरो मे विठ्ठलः पातु कपालौ मुद्गरप्रियः नेत्रयोर्विष्णुरूपी च वैकुण्ठो घ्राणमेव च मुनिसेव्यो मुखं पातु दन्तपङ्क्तिसुरेश्वरः विद्याधीशस्तु मे जिह्वां कण्ठं विश्वेशवन्दितः व्यापको हृदयं पातु स्कन्धौ पातु सुखप्रदः भुजौ मे नृहरिः पातु करौ च सुरनायकः मध्यं पातु सुराधीशो नाभिं पातु सुरालयः सुरवन्द्यकटिं पातु जानुनी कमलासनः जङ्घे पातु हृषीकेश पादौ पातु त्रिविक्रमः अखिलं च शरीरं मे पादं गोविन्दमाधवौ अकारौ व्यापको विष्णुरक्षरात्मक एव च पावकः सर्वपापानाम् अकाराय नमो नमः तारकः सर्वभूतानां धर्मशास्त्रेषु गीयते पुनातु विश्वभुवनं त्वा ओङ्काराय नमो नमः मूलप्रकृतिरूपाय महामाया च वैष्णवी तस्या बीजेन संयुक्तो यकाराय नमो नमः वैकुण्ठाधिपतिः साक्षात् वैकुण्ठपददायकं वैजयन्ती समायुक्तो विकाराय नमो नमः स्नातः सर्वेषु तीर्थेषु पूतो यज्ञादिकर्मसु पावनो द्विजपङ्क्तीनां टकाराय नमो नमः वाहनं गरुडो यस्य भुजङ्गशयनं तथा वामभागे च लक्ष्मीश्च लकाराय नमो नमः नारदादिसमायुक्तं वैष्णवं परमं पदं लभते मानवो नित्यं वैष्णवं धर्ममाश्रितः व्याधयो विलयं यान्ति पूर्वकर्मसमुद्भवाः भूतानि च पलायन्ते मन्त्रोपासकदर्शनात् इदं षडक्षरं स्तोत्रं यो जपेत् श्रद्धयान्वितः विष्णुसायुज्यमाप्नोति सत्यं सत्यं न संशयः इति श्री पद्मपुराणे सूतशौनकसंवादे श्रीविठ्ठलकवचं सम्पूर्णम्।